भक्तस्य विप्रस्य नित्यं कर्मानुतिष्ठत मोक्षदं मुनयः स्नानं गंगायां स्वर्गदं विदुः अतिप्रभावयुक्तासि त्रैलोक्यस्यापि पावनी जनित्री सर्वदेवानां उमा देव्यसि नो नदी देवानां त्वं धृतिर्देवी देवानां भारती यथा तृप्तिश्च सर्वभूतानां निम्नगे त्वं सदा भुवि प्रसादं कुरु मे देवी निर्गच्छ भवनादितः अविक्षुब्धेन मनसा देशस्यास्य हिते रता अर्धं देहाद्धरस्य त्वं देवपत्न्यसि नो नदी सिन्धुसङ्गमनं यावत् धावन्ती याहि मेऽर्थिता पतिस्ते शङ्करस्त्वेको नापरोद्भिरितस्ततः सिन्धुसङ्गमनेनाशु व्रजस्व स्वपतिं शिवं निशम्यैव पुनर्देवी सस्मारोक्तं यथा स्वयं स्मृत्वा सोत्कण्ठिता भर्तुर्गमने मतिमादधे ततो वेगेन महता सीमन्तमिव कुर्वती हिमाचलस्य प्रययौ तोयशैलोपमा नदी ततस्तु सङ्गता नद्या कृष्णया सह पार्थिव तथा सरिद्वराभिश्च शततोऽथ सहस्रशः स्वैराजकानां मध्येन मात्राणां चैव भागशः भोगप्रस्थमतिक्रम्य गङ्गया सह सङ्गता एषा हि पापशमनी वितस्ता निम्नगोत्तमा कश्यपश्यतु वाक्येन लक्ष्म्या सह गता क्षितिम् अदितिश्च दितिश्चैव शची च मुनिजेश्वर तपनस्य सुताया च या च गङ्गा सरिद्वरा एवं वसन्त्यां प्रययौ कश्मीरायां चतुर्युगम् पर्णे चतुर्युगे तस्मिन् कृत्वा धान्यादिसङ्ग्रहम् आश्वयुज्यामतीतायां निर्ययुर्मानवा बहिः काश्यपश्चन्द्रदेवाख्यो वृद्धो ब्राह्मणपुङ्गवः न निर्जगाम निर्वेदात् चोदितोऽर्थेन भाविना क्रीडानिमित्तञ्च भयान् निकुम्भस्य न घातितः ब्राह्मणेन पिशाचास्तु चिक्रीडुस्तेन ते तदा रज्जुबन्धेन तु यथा पक्षिणा नृपदारका कल्यमानः पिशाचैस्तु निर्वेदं परमं ययौ हिमेन शीतेन तथा पिशाचैः सम्पीड्यमानो द्विजवृद्धवर्यः बभ्राम तत्रैव विमूढचेता भ्रमन्ययौ यत्र स नागराज यस्मिन् देशे त्वनन्तेन हलं पूर्वं निवेशितम्।